चरकसंहिता चिकित्सास्थानं सप्तदशोऽध्यायः हिक्काश्वासचिकित्सितम्। अथातो हिक्काश्वासचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। वेदलोकार्थतत्त्वज्ञमात्रेयं ऋषिमुत्तमम् अपृच्छत् संशयन् धीमान् अग्निवेशः कृताञ्जलिः। य इमे द्विविधाः प्रोक्तास्त्रिदोषास्त्रिप्रकोपणाः रोगा नानात्मकास्तेषां कस्को भवति दुर्जयः। अग्निवेशस्य तद्वाक्यं श्रुत्वा मतिमतां वरः उवाच परमप्रीतः परमार्थविनिश्चयम्। कामं प्राणहरा रोगा बहवो न तु ते तथा यथा श्वासश्च हिक्का च प्राणानाशु निकृन्ततः। अन्यैरप्युपसृष्टस्य रोगैर्जन्तोः पृथग्विधैः अन्ते संजायते हिक्का श्वासो वा तीव्रवेदनः। कफवातात्मकावेतौ पित्तस्थानसमुद्भवौ हृदयस्य रसादीनां धातूनां चोपशोषणौ। तस्मात् साधारणावेतौ मतौ परमदुर्जयौ मिथ्योपचरितौ क्रुद्धौ हत आशीविषाविव। पृथक् पञ्चविधावेतौ निर्दिष्टौ रोगसंग्रहे तयोः शृणु समुत्थानल्लिङ्गै च सभिषग्जितम्। रजसा धूमवाताभ्यां शीतस्थानाम्बुसेवनात् व्यायामात् ग्राम्यधर्माध्वरूक्षान्नविषमाशनात् आमप्रदोषादानाहाद्रौक्ष्यादत्यपतर्पणात् दौर्बल्यान्मर्मणोघातात् द्वन्द्वाच्छुध्यति योगतः। अतिसारज्वरच्छर्दिप्रतिश्याय क्षतक्षयात् रक्तपित्तादुदावर्ताद्विसूच्यलसकादपि पाण्डुरोगाद्विषाच्चैव प्रवर्तेते गदाविमौ निष्पावमाशपिण्याकतिलतैलनिषेवणात्। पिष्टशालूकविष्टम्भिविदाहि गुरुभोजनात् जलजानूपपिशितदध्यामक्षीरसेवनात्। अभिष्यन्द्युपचाराच्च श्लेष्मलानायि च सेवनात् कण्ठोरसः प्रतिघाताद् विबन्धैश्च पृथग्विधैः। मारुतः प्राणवाहिनी स्रोतांस्याविश्य कुप्यति उरस्थः कफमुद्धूय हिक्काश्वासान् करोति सः। घोरान् प्राणोपरोधाय प्राणिनां पैच च। उभयोः पूर्वरूपाणि शृणु वक्ष्याम्यतः परम्। कण्ठोरसोर्गुरुत्वं च वदनस्य कषायता हिक्कानां पूर्वरूपाणि कुक्षेराटोप एव च। आनाहः पार्श्वशूलै च पीडनं हृदयस्य च प्राणस्य च विलोमत्वं श्वासानां पूर्वलक्षणम्। प्राणोदकान्नवाहिनी स्रोतांसि सकफोऽनिलः हिक्काः करोति संरुध्य तासांलिङ्गं पृथक् शृणु। क्षीणमांसबलप्राणतेजसः सकफोऽनिलः गृहीत्वा सहसा कण्ठमुच्चैर्घोषवतीं भृशम्। करोति सततं हिक्कामेकद्वित्रिगुणं तथा प्राणः स्रोतांसि मर्माणि संरुध्योष्माणमेव च। संज्ञां मुष्णाति गात्राणां स्तम्भं संजनयत्यपि मार्गै चैवान्नपानानां ऋणद्युपहतस्मृतेः। साश्रुविप्लुतनेत्रस्य स्तब्धशङ्खच्युतभ्रुवः सक्तजल्पप्रलापस्य निर्वृतिन्नाधिगच्छतः। महामूला महावेगा महाशब्दा महाबला महाहिक्केति सा नृणां सद्यः प्राणहरा मता इति महाहिक्का। हिक्कते यः प्रवृद्धस्तु कृशो दीनमना नरः जर्जरेणोरसा कृच्छ्रं गम्भीरमनुनादयन् संजृम्भन् संक्षिपैश्चैव तथाङ्गानि प्रसारयन् पार्श्वे चोभे समायम्य
कूजन् स्तम्भरुगर्दितः। नाभेः पक्वाशयाद्वापि हिक्का चास्योपजायते, क्षोभयन्ती भृशन्देहन्नामयन्तीव ताम्यतः। रुणद्युच्छ्वासमार्गन्तु प्रनष्टबलचेतसः, गम्भीरा नाम सा तस्य हिक्का प्राणान्तिकी मता। इति गम्भीरा हिक्का। व्यपेता जायते हिक्का यान्नपाने चतुर्विधे, आहारपरिणामान्ते भूयश्च लभते बलम्। प्रलापवम्यतिसार तृष्णार्तस्य विचेतसः, जृम्भिणो विप्लुताक्षस्य शुष्कास्यस्य विनामिनः। पर्याध्मातस्य हिक्का या जतृमूलादसन्तता, सा व्यपेतेति विज्ञेया हिक्का प्राणोपरोधिनी। इति व्यपेता हिक्का। क्षुद्रवातो यदा कोष्ठाद्व्यायामपरिघट्टितः, कण्ठे प्रपद्यते हिक्कान् तदा क्षुद्रां करोति सः। अतिदुःखा न सा चोरः शिरोमर्मप्रबाधिनी, न चोच्छ्वासान्नपानानां मार्गमावृत्य तिष्ठति। वृद्धिमायस्यतो याति भुक्तमात्रे च मार्दवम्, यतः प्रवर्तते पूर्वं तत एव निवर्तते। हृदयं क्लोमकण्ठै च तालुकै च समाश्रिता, मृद्वी सा क्षुद्रहिक्केति नृणां साध्या प्रकीर्तिता। इति क्षुद्रहिक्का। सहसात्यभ्यवहृतैः पानान्नैः पीडितोऽनिलः, ऊर्ध्वं प्रपद्यते कोष्ठान्मद्यैर्वातिमदप्रदैः। तथातिरोषभाष्याध्वहास्यभारातिवर्तनैः, वायुः कोष्ठगतो धावन् पानभोज्यप्रपीडितः। उरः स्रोतः समाविश्य कुर्याद्हिक्कान् ततोऽन्नजां, तथा शनैरसम्बन्धं क्षुवंश्चापि स हिक्कते। न मर्मबाधा जननी नेन्द्रियाणां प्रबाधिनी, हिक्का पीते तथा भुक्ते शमै याति च सान्नजा। इति अन्नजा हिक्का। अतिसञ्चितदोषस्य भक्तच्छेदकृशस्य च, व्याधिभिः क्षीणदेहस्य वृद्धस्यातिव्यवायिनः। आसांया सा समुत्पन्ना हिक्का हन्त्याशु जीवितं, यमिका च प्रलापार्ति तृष्णामोहसमन्विता। अक्षीणश्चाप्यदीनश्च स्थिरधात्विन्द्रियश्च यः, तस्य साधयितुं शक्या यमिका हन्त्यतोऽन्यथा। यदा स्रोतांसि संरुध्य मारुतः कफपूर्वकः, विष्वग्व्रजति संरुद्धस्तदा श्वासान् करोति सः। उद्धूयमानवातो यः शब्दवद्दुःखितो नरः, उच्चैः श्वसिति संरुद्धो मत्तर्षभ इवानिशम्। प्रनष्टज्ञानविज्ञानस्तथा विभ्रान्तलोचनः, विकृताक्ष्याननो बद्धमूत्रवर्चा विशीर्णवाक्। दीनः प्रश्वसितै चास्य दूराद्विज्ञायते भृशं, महाश्वासोपसृष्टः स क्षिप्रमेव विपद्यते। इति महाश्वासः। दीर्घं श्वसिति यस्तूर्ध्वं न च प्रत्याहरत्यधः, श्लेष्मावृतमुखस्रोताः क्रुद्धगन्धवहार्दितः। ऊर्ध्वदृष्टिर्विपश्यंश्च विभ्रान्ताक्ष इतस्ततः, प्रमुह्यन् वेदनार्तश्च शुष्कास्योरतिपीडितः। ऊर्ध्वश्वासे प्रकुपिते यदः श्वासो निरुध्यते, मुह्यतस्ताम्यतश्चोर्ध्वं श्वासस्तस्यैव हन्त्यसून्। इति ऊर्ध्वश्वासः। यस्तु श्वसिति विच्छिन्नं सर्वप्राणेन पीडितः, न वा श्वसिति दुःखार्तो मर्मच्छेदरुगर्दितः। आनाह स्वेदमूर्च्छार्तो दह्यमानेन बस्तिना, विप्लुताक्षः परिक्षीणः श्वसन् रक्तैकलोचनः।
विचेताः परिशुष्कास्यो विवर्णः प्रलपन्नरः छिन्नश्वासेन विच्छिन्न स शीघ्रं प्रजहात्यसून् इति छिन्नश्वासः। प्रतिलोमयि यदा वायुः स्रोतांसि प्रतिपद्यते ग्रीवां शिरश्च संगृह्य श्लेष्माणं समुदीर्य च करोति पीनसं तेन रुद्धो घुर्घुरुकं तथा अतीव तीव्रवेगै च श्वासं प्राणप्रपीडकम् प्रताम्यत्यतिवेगाच्च कासते सन्निरुध्यते प्रमोहं कासमानश्च स गच्छति मुहुर्मुहुः। श्लेष्मण्यमुच्यमाने तु भृशं भवति दुःखितः तस्यैव च विमोक्षान्ते मुहूर्तं सुखम्। अथास्योध्वंसते कण्ठः कृच्छ्राच्छक्नोति भाषितुं न चापि निद्रां लभते शयानः श्वासपीडितः पार्श्वे तस्यावगृह्णाति शयानस्य समीरणः आसीनो लभते सौख्यमुष्णै चैवाभिनन्दति उच्छ्रिताक्षो ललाटेन स्विद्यता भृशमर्तिमान् विशुष्कास्यो मुहुश्वासो मुहुश्चैवावधम्यते मेघाम्बुशीतप्राग्वातैः श्लेष्मलैश्चाभिवर्धते स याप्यस्तमकश्वासः साध्यो वा स्यान्नवोत्थितः इति तमकश्वासः। ज्वरमूर्च्छापरीतस्य विद्यात् प्रथमकन्तुतम् उदावर्तरजोजीर्णक्लिन्नकायनिरोधजः तमसा वर्धतेत्यर्थं शीतैश्चाशु प्रशाम्यति मज्जतस्तमसीवास्य विद्यात् सन्तमकन्तुतम् इति प्रथमकसन्तमकश्वासौ। रूक्षायासोद्भवः कोष्ठे क्षुद्रो वात उदीरयन् क्षुद्रश्वासो नसोत्यर्थं दुःखेनाङ्गप्रबाधकः हिनस्ति न स गात्राणि न च दुःखो यथेतरे न च भोजनपानानां निरुणद्युचितां गतिम् नेन्द्रियाणां व्यथान्नापि काञ्चिदापादये द्रुजं ससाध्य उक्तो बलिनः सर्वे चाव्यक्तलक्षणाः इति श्वासाः समुद्दिष्टा हिक्काश्चैव स्वलक्षणैः येषां प्राणहरा वर्ज्या घोरास्ते ह्याशुकारिणः भेषजैः साध्ययाप्यांस्तु क्षिप्रं विषगुपाचरेत् उपेक्षिता दहेयुर्हि शुष्कं कक्षमिवानलः कारणस्थानमूलैक्यादेकमेव चिकित्सितं द्वयोरपि यथा दृष्टमृषिभिस्तन्निबोधत हिक्काश्वासार्दितं स्निग्धैरादौ स्वेदैरुपाचरेत् आक्तंलवणतैलेन नाडीप्रस्तरसङ्करैः तैरस्य ग्रथितः श्लेष्मा स्रोतस्वभिविलीयते खानि मार्दवमायान्ति ततो वातानुलोमता यथाद्रिकुञ्जेष्वर्कांशु तप्तं विष्यन्दते हिमं श्लेष्मा तप्तः स्थिरो देहे स्वेदैर्विष्यन्दते तथा स्विन्नै ज्ञात्वा ततस्तूर्णं भोजयेत् स्निग्धमोदनं मत्स्यानां शूकराणां वा रसैर्दध्युत्तरेण वा ततः श्लेष्मणि संवृद्धे वमनं पाययेत्तु तं पिप्पलीसैन्धवक्षौद्रैर्युक्तं वाताविरोधि यत् निर्हृते सुखमाप्नोति स कफे दुष्टविग्रहे स्रोतःसु च विशुद्धेषु चरत्यविहतोऽनिलः लीनश्चेद्दोषशेषः स्याद्धूमैस्तन्निर्हरेद्बुधः हरिद्रां पत्रमेरण्डमूलल्लाक्षां मनः शिलां स देवदार्वलं मांसीं पिष्ट्वा वर्तिं प्रकल्पयेत् तां घृताक्तां पिबेद्धूमै यवैर्वा घृतसंयुतैः मधूच्छिष्टं सर्जरसं घृतं मल्लकसम्पुटे कृत्वा धूमं पिबेच्छृङ्गं बालं वा स्नायु वा गवाम् स्योनाकवर्धमानानां नाडीं शुष्काङ्कुशस्य वा
पद्मकं गुग्गुलुल्लोहं शल्लकीं वा घृताप्लुतम् स्वरक्षीणातिसारासृक्पित्तदाहानुबन्धजान् मधुरस्निग्धशीताद्यैर्हिक्काश्वासानुपाचरेत् न स्वेद्याः पित्तदाहार्ता रक्तस्वेदातिवर्तिनः क्षीणधातुबला रूक्षा गर्भिण्यश्चापि पित्तलाः कोष्णैः काममुरः कण्ठं स्नेहसेकैः सशर्करैः उत्कारिकोपनाहैश्च स्वेदयेन्मृदुभिः क्षणम् तिलोमामाशगोधूमचूर्णैर्वातहरैः सह स्नेहैश्चोत्कारिकासाम्लैः सक्षीरैर्वा कृता हिता नवज्वरामदोषेषु रूक्षस्वेदं विलङ्घनं समीक्षोल्लेखनं वापि कारयेल्लवणाम्बुना अतियोगोद्धतं वातं दृष्ट्वा वातहरैर्भिषक् रसाद्यैर्नातिशीतोष्णैरभ्यङ्गैश्च शमन्नयेत् उदावर्ते तथाध्माने मातुलुङ्गाम्लवेतसैः हिङ्गुपीलुबिडैश्चान्नैयुक्तं स्यादनुलोमनम् हिक्काश्वासामयी ह्येको बलवान् दुर्बलोऽपरः कफाधिकस्तथैवैको रूक्षो बहुवनिलोऽपरः कफाधिके बलस्थे च वमनं सविरेचनं कुर्यात् पथ्याशिने धूमलेहादिशमनं ततः वातिकान् दुर्बलान् बालान् वृद्धांश्चानिलसूदनैः तर्पयेदेव शमनैः स्नेहयूषरसादिभिः अनुत्क्लिष्टकफास्विन्न दुर्बलानां विशोधनात् वायुर्लब्धास्पदो मर्म संशोष्याशु हरेदसून् दृढान् बहुकफांस्तस्माद् रसैरानूपवारिजैः तृप्तान् विशोधयेत् स्विन्नान् ब्रूहयेदितरान् भिषक् बर्हितित्तिरिदक्षाश्च जाङ्गलाश्च मृगद्विजाः दशमूलीरसे सिद्धाः कौलत्थे वा रसे हिताः निदिग्धिकां बिल्वमध्यं कर्कटाख्यान् दुरालभां त्रिकण्टकं गुडूची च कुलत्थांश्च सचित्रकान् जले पक्त्वा रसः पूतः पिप्पलीघृतभर्जितः सनागरः सलवणः स्याद्यूषो भोजने हितः रास्नाम्बलां पैचमूलं ह्रस्वं मुद्गान् सचित्रकान् पक्त्वाम्भसि रसे तस्मिन् यूषः साध्यश्च पूर्ववत् पल्लवान् मातुलुङ्गस्य निम्बस्य कुलकस्य च पक्त्वा मुद्गांश्च सव्योषान् क्षारयूषं विपाचयेत् दत्त्वा सलवणं क्षारं शिग्रूणि मरिचानि च युक्त्या संसाधितो यूषो हिक्काश्वासविकारनुत् कासमर्दकपत्राणां यूषः शोभाञ्जनस्य च शुष्कमूलकयूषश्च हिक्काश्वासनिवारणः सदधिव्योषसर्पिष्को यूषो वार्ताकजो हितः शालिषष्टिकगोधूम यवान्नान्यनवानि च हिङ्गुसंवर्चला जाजी बिडपौष्करचित्रकैः सिद्धाकर्कटशृङ्ग्या च यवागुः श्वासहिक्किनाम् दशमूली शटीरास्ना पिप्पलीमूलपौष्करैः शृङ्गीतामलकी भार्गी गुडूची नागराम्बुभिः यवागुं विधिना सिद्धां कषायं वा पिबेन्नरः कासहृद्ग्रहपार्श्वार्तिहिक्काश्वासप्रशान्तये पुष्कराह्वशटीव्योष मातुलुङ्गाम्लवेतसैः योजयेदन्नपानानि ससर्पिर्बिडहिङ्गुभिः दशमूलस्य वा क्वाथमथवा देवदारुणः तृषितो मदिरां वापि हिक्काश्वासी पिबेन्नरः पाठां मधुरसां रास्नां सरलं देवदारु च प्रक्षाल्य जर्जरीकृत्य सुरामण्डे निधापयेत् तं मन्दलवणं कृत्वा भिषक्प्रसृतसंमितं पाययेत्तु ततो हिक्काश्वासश्चैवोपशाम्यति हिङ्गुसंवर्चलं कोलं
समङ्गां पिप्पलीं बलां मातुलुङ्गरसे पिष्टमारनालेन वा पिबेत्। सौवर्चलन्नागरैः च भार्गीं द्विशर्करायुतम् उष्णाम्बुना पिबेदेतद्धिक्काश्वासविकारनुत्। भार्गीनागरयोः कल्कं मरीचक्षारयोस्तथा पीतद्रुचित्रकास्फोटा मूर्वाणाय चाम्बुना पिबेत्। मधुलिका तुगाक्षीरी नागरं पिप्पली तथा उत्कारिका घृते सिद्धा श्वासे पित्तानुबन्धजे। श्वाविधं शशमांसै च शल्लकस्य च शोणितं पिप्पलीघृतसिद्धानि श्वासे वातानुबन्धजे। सुवर्चलारसो दुग्धं घृतं त्रिकटुकान्वितं शाल्योदनस्यानुपानौ वातपित्तानुगे हितं। शिरीषपुष्पस्वरसः सप्तपर्णस्य वा पुनः पिप्पली मधुसंयुक्तः कफपित्तानुगे मतः। मधुकं पिप्पलीमूलं गुडो गोश्वशकृद्रसः घृतं क्षौद्रं कासश्वासहिक्काभिष्यन्दिनां शुभम्। खराश्वोष्ट्रवराहाणां मेषस्य च गजस्य च शकृद्रसं बहुकफे चैकैकं मधुना पिबेत्। क्षारै चाप्यश्वगन्धाया लिह्यान्ना क्षौद्रसर्पिषा मयूरपादनालं वा शकलं शल्लकस्य वा। श्वाविज्जाण्डकचाषाणां रोमाणि कुररस्य वा शृङ्गेकद्विषफानां वा चर्मास्थीनि खुरांस्तथा। सर्वाण्येकैकशो वापि दग्ध्वा क्षौद्रघृतान्वितं चूर्णं लीढ्वा जयेत्कासं हिक्कां श्वासै च दारुणम्। एते हि कफसंरुद्धगतिप्राणप्रकोपजाः तस्मात्तन्मार्गशुद्ध्यर्थं देया लेहा न निष्कफे। कासिनेच्छर्दनं दद्यात् स्वरभङ्गे च बुद्धिमान् वातश्लेष्महरैर्युक्तं तमकेतुविरेचनम्। उदीर्यते भृशतरं मार्गरोधाद्वहज्जलं यथा तथानिलस्तस्य मार्गं नित्यं विशोधयेत्। षटीचोरकजीवन्ती त्वङ्मुस्तं पुष्कराह्वयं सुरसन्तामलक्येला पिप्पल्यगुरुनागरम्। वालकै च समैचूर्णं कृत्वाष्टगुणशर्करं सर्वथा तमके श्वासे हिक्कायाय च प्रयोजयेत्। मुक्ताप्रवालवैदूर्य शङ्खस्फटिकमैजनं ससारगन्धकाचार्कसूक्ष्मैलालवणद्वयं ताम्रायो रजसी रूप्यं ससौगन्धिकसीसकं जातीफलं क्षणाद्बीजमपामार्गस्य तण्डुलाः। येषां पाणितलै चूर्णं तुल्यानां क्षौद्रसर्पिषा हिक्कां श्वासै च कासै च लीढमाशु नियच्छति। ऐजनात्तिमिरं काचन्नीलिकां पुष्पकं तमः मल्यं कण्डूमभिष्यन्दमर्म चैव प्रणाशयेत् इति मुक्ताद्यैचूर्णम्। षटीपुष्करमूलानाय चूर्णमामलकस्य च मधुना संयुतल्लेह्यै चूर्णं वा काललोहजम्। सशर्करान् तामलकीन् द्राक्षां गोश्वशकृद्रसं तुल्यं गुडं नागरै च प्राशयेन्नावयेत्तथा। लशुनस्य पलाण्डोर्वा मूलं गृञ्जनकस्य वा नावयेच्चन्दनं वापि नारीक्षीरेण संयुतं सुखोष्णं घृतमण्डं वा सैन्धवेनावचूर्णितं नावयेन्माक्षिकीं विष्ठामलक्तकरसेन वा। नारीक्षीरेण सिद्धं वा सर्पिर्मधुरकैरपि पीतन्नस्तो निषिक्तं वा सद्यो हिक्कान्नियच्छति। सकृदुष्णं सकृच्छीतं व्यत्यासाधिक्किनां पयः पानेनस्तः क्रियायां वा शर्करा मधुसंयुतम्। अधोभागैर्घृतं सिद्धं सद्यो हिक्कान्नियच्छति पिप्पली मधुयुक्तौ वा रसौ धात्रीकपित्थयोः। लाजालाक्षा मधुद्राक्षा पिप्पल्यश्वशकृद्रसान्
लीयात्कोलमधुद्राक्षा पिप्पली नागराणि वा। शीताम्बुसेकः सहसा त्रासो विस्मापनं भयम्। क्रोधहर्षप्रियोद्वेगा हिक्का प्रच्यावना मताः। हिक्काश्वासविकाराणान्निदानं यत्प्रकीर्तितं वर्ज्यमारोग्यकामैस्तद्हिक्काश्वासविकारिभिः। हिक्काश्वासानुबन्धा ये शुष्कोरः कण्ठतालुकाः प्रकृत्या रूक्षदेहाश्च सर्पिर्भिस्तानुपाचरेत्। दशमूलरसे सर्पिर्दधिमण्डे च साधयेत् कृष्णासौवर्चलक्षारवयस्था हिङ्गुचोरकैः। कायस्थया च तत्पानाद्धिक्काश्वासौ प्रणाशयेत्। तेजोवत्यभया कुष्ठं पिप्पली कटुरोहिणी। भूतिकं पौष्करं मूलं पलाशश्चित्रकः शटी। सौवर्चलं तामलकी सैन्धवं बिल्वपेशिका। तालीसपत्रैः जीवन्ती वचा तैरक्षसंमितैः। हिङ्गुपादैर्घृतप्रस्थं पचेत्तोये चतुर्गुणे। एतद्यथाबलं पीत्वा हिक्काश्वासौ जयेन्नरः। शोथानिलार्षो ग्रहणी हृत्पार्श्वरुज एव च। इति तेजोवत्यादिघृतम्। मनःशिलासर्जरसलाक्षा रजनिपद्मकैः मैजिष्ठैलैश्च कर्षांशैः प्रस्थः सिद्धो घृताद्हितः। जीवनीयोपसिद्धं वा सक्षौद्रं लेहयेद्घृतं। त्र्यूषणं दाधिकं वापि पिबेद्वासा घृतं तथा। इति मनःशिलादिघृतम्। यत्किञ्चित् कफवातघ्नमुष्णं वातानुलोमनं भेषजं पानमन्नं वा तद्धितं श्वासहिक्किने। वातकृद्वा कफहरं कफकृद्वा निलापहं कार्यन्नैकान्तिकं ताभ्यां प्रायः श्रेयो निलापहम्। सर्वेषां ब्रूहणे ह्यल्पः शक्यश्च प्रायशो भवेत्। नात्यर्थं शमने पायो भृशो शक्यश्च कर्शने। तस्माच्छुद्धानशुद्धांश्च शमनैर्ब्रूहणैरपि हिक्काश्वासार्दितान् जन्तून् प्रायशः समुपाचरेत्। तत्र श्लोकः दुर्जयत्वे समुत्पत्तौ क्रियैकत्वे च कारणं लिङ्गं पथ्यै च हिक्कानां श्वासानाय चेह दर्शितम्। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते अप्राप्ते दृढबलसम्पूरिते चिकित्सास्थाने हिक्काश्वासचिकित्सितं नाम 17 अध्यायः।